ओम श्री गुरुभ्यो नमः। हरिः ओम्। शुक्लां भरवरं विष्णुं शिवरणं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये वक्रतुण्डमहाकाय कोटिसूर्यात्मप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वथा। आसनप्राणायामो सङ्कल्पः विष्णोराज्ञे द्वितीयपुरः कल्पे वैवस्वतमन्वन्तरे हरिविद्यकण्ठे देशे गोदावर्याः दक्षिणे तीरे शालिवांशे क्षेत्रे अस्मिन् वर्तमाने व्यवहारचन्द्रमानेन ब्रह्मादिषष्टिसंवत्सराणामध्ये विश्ववसुनाम संवत्सरे मुखः दक्षिणापुण्यकाले हेमन्तऋतौ हेमन्तऋतौ शुक्लपक्षे द्वादशी उदरत्रयोदशान्तो वासरः वासरस्तुः भवन्तः शुभामङ्गलवासयुक्तायाम् एवं गुणविशेषण विशिष्टायां श्रुतमहागणपतिसुब्रह्मण्यसमेतः साम्बपरमेश्वरमृत्युञ्जयस्वामिसमेतः ओमतः माङ्गल्यकारकमहादेवताः सेवं गिरिता परमेश्वरता गिरिमां सेवा कर्तुः गिरिमां आयुष्यस्थाने आरोग्यस्थाने सर्वकारिकविशेषः शुभप्रवर्तकः एकवारः ललिता सहस्रनाम पारायणस्य कर्मकर्षण सङ्कल्पे विनियोगः शरणप्पानां मघानक्षत्रं तथा सिंहराशेः आदिनारायणां हरिमानस्यः नामनक्षत्राणां विमानस्यः गोत्रोद्भवस्यः अतः हरिमानस्यः सौम्यानां मूलाधनस्राशेः कृष्णप्रसन्नाचानां रोहिणनक्षत्रं तथा शिवराशेः हरिमानस्यः साधुसंस्थानं क्षेमस्य विद्याविषया वीर्यानन्द आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाम्यमोक्षः चतुर्विधफलपुरुषार्थसिद्ध्यर्थमात्मजः कृते स्मृतिपुराणपरिमाणस्य फलप्राप्त्यर्थं सर्वमङ्गलकारकसिद्ध्यर्थं मनोकामनः इष्टसिद्ध्यर्थं ज्ञानवैराग्यसिद्ध्यर्थं सकलग्रहपीडापरिहारार्थं धन्यवादसस्वनिलसेवाकर्तॄणां सहस्रनामपारायणस्य कर्मकर्षेणः विमानस्यः सकुटुम्बानां सपरिवासकाङ्गिरिः सङ्कल्पं समर्पयामि। निर्विघ्नदोषपीडापरिहारार्थं महागणपतिं प्रार्थनां करिष्ये। योगस्तैकदन्तस्तकपिलोगजकर्णिकः लम्बोदरस्तविकटो विघ्ननाशो गणाधिपः गणाध्यक्षो मानस्यन्तो गजाननः वक्रतुण्डाशुर्पकर्णो हेरम्भो स्कन्दपूर्वजभावाभिषेकानि यत्पटे सुनिताभिः विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सन्धामे सर्वकार्येषु विघ्नस्तस्मिकागते भद्रं करुणैः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यत्राः स्थिरैरङ्गे दृष्टुमासस्य नो विषयेव देवहितमिदायुः स्वस्ति न हिन्दो वृद्धसमाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्साक्षोरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातुः। तं नमस्ते गणपतेः त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि तं साक्षात् नित्यं ततं वक्ष्मि सत्यं वक्ष्मि अवसन्ताम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अपामोचानवशश्रम् अवपश्चात्ताहात् अवपुरस्ताहात् अवोत्तरस्ताहात् अवदक्षिणात्ताहात् अवचोद्धत्ताहात्। भागरत्ताः सर्वतो भां पाहि पाहि समन्तात् त्वं भान्वयस्त्वं चिन्मयः तमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दः तुरीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोचायते सर्वं जगदिदं त्वत्प्रतिष्ठते सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो यो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः अवस्थात्रयातीतः देहत्रयातीतः कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं ब्रह्मस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुरो पूर्वोच्चारवर्ण आदिस्तदनन्तरमनुस्वारपरपरः अद्वेहेन्द्रसुतं कालेन वृद्धं एतत्तव मनस्वरूपं विकारः पूर्वरूपं महारो मध्यमरूपं मनस्वारस्यानन्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सर्वमिता सन्धिः सैषा गणेशविद्यागणकर्षिः इच्छद्गायत्री सन्तः महागणपतिर्देवतवो गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रदं च वरदं हस्ते दध्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धाविरक्ताङ्गं रक्तपुष्पे सुपूजितं भक्तारकं तिलं देवं जगत्कारणमच्युतामाविर्भूतं सृष्टादौ प्रकृतेः पुरुषात्परम् एवं ध्यायतयो नित्यं सह योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तुलम्बोदरः। एकदन्ताय विघ्नराजशिवसुताय श्री वरवरदमूर्तये नमो नमः। एतत्तदर्वशेषो यो दिव्ये सम्ब्रह्मभूयाय कल्पते सर्वविघ्ने बाधते सर्वत्र सुखमेकते स पञ्चमहापापाः प्रमुच्यते सायवदीयानो दिवसङ्कृतं पापं नाशयति प्रातर्धीयानो रात्रे कृतं पापं नाशयति सायं प्रातः बहिर्जानो पापो पापो भवति सम्पत्प्रदियानपतिभवति धर्मार्थकाममोक्षं च विन्दतिः। इदमतरवशेषाशिष्यायुर्देहं योगिविमोहाभ्यासतिगस्पापैहान्तपदे सहस्रावर्तनाभ्यं यं कामपदे चेतं तमनेन साधयेतनेन गणपतिरविषञ्चतिः उपाध्येवचतुर्धामनशञ्चपति सविद्यावन् भवति तदर्पणवाक्यं ब्रह्मध्यावरणं विद्यानरवेदिकदासने तेयो दुर्गां पुरैरजिते समयश्रवणोपभवते यो राजे रीति सेषोपान् भवति समेधावन् भवति यो मोदकसहस्रेण ते शिवाञ्चलपरो वा भवति यस्ताद्यसमिद्धर्यतिः सर्वं लभते सर्वं लभते सम्यक् सूर्यभक्तश्रीयुपदे महाद्योर्जनासनिधो महाशब्दासिद्धमन्त्रो भवति महाविघ्नाः प्रमुच्यते महादोषाः प्रमुच्यते महापापाः प्रमुच्यते महाभक्तव्याः प्रमुच्यते सर्वविद्भवते सर्वविद्भवति एवं वेद आदोलयिलक्षमन्तं चित्रं धामं संकृपाय महासदक्षिणेन विद्वा हित्वा तदेकोऽहं कपिदेहश्चं तवीनगं तविवाक्रमोभिः अहित्वा शूरदेवानः वर्ताः सोऽधिस्सनगम् एवं न कापालयन्ते ये त्वं समावेशानं स्वस्वराज्यं नरादसामद्विषन्नः प्रस्तोषात्पदा सत्सवत्सामरीयमानाः अभिराजसाचकुलत आरोपदक्षिणाभिसन्धेन पुरुषः इन्द्रमानवसो निर्भागुभद्रमस्वावरदशदादृष्टाजनानां तदाः शुश्चरस्सवेदः इन्द्रामायमपते अस्ति वाचो विप्रेते सनिग्रहः स्वामिस्तं सनिहितस्योजवस्ते भाज अस्मभ्यं विश्वश्चन्द्रः वसे समक्षो चन्द्रे गणानाहं वामहे कविं कवीनाम् उपवस्त्रवस्त्रवन्तेश्वरागं ब्रह्मणागं मनस्पन आसन्धन्वद्विः सीदसारं श्रीगीतगणपते गणेशस्वावाह उर्वीरतमं कवीः वृते तत्रे चेकञ्चनारेवः वर्कं भगवञ्चित्तवर्ष विख्यानो भगवन्नादमानस्तकभवति वसुपदे सकैः ऋणं तते ऋणकृस्य शिष्णुवत्तेः चिदावजाराहे अस्मान् ऋणं निसरिसादेवं गौरीपुत्रं विनायकं भर्तावासं परे नित्यं मायोकाम्यासिद्धिः प्रथमं भक्तबन्धं च एकदन्तं तृतीयकं तथैनं कृष्णवेङ्गाक्षं गजावत्तं तृप्तकं लम्बोदरं पञ्चपञ्चाशतं विकटवेदसः सप्तमं विघ्नराजेन्द्रं पूर्णवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेनरः न च विघ्नवयं तस्य सर्वसिद्धिकरं प्रभोः विद्यार्तिलभते विद्यां धनात् धनान् आयुष्यात् लभते आयुष्यान् आरोग्यात् लभते आरोग्यान् उद्योगात् लभते उद्योगान् विवाहात् लभते विवाहान् पुत्रात् लभते पुत्रान् मोक्षात् लभते मोक्षान् जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् अस्तेभ्यो ब्राह्मणेभ्यश्च हरिहित्वाय समर्पयेत्। ॐ अस्य श्रीललिता सहस्रनामस्तोत्रमाला मन्त्रस्य वशिन्ध्यादिवाग्देवतार्षेण अनुष्टुप्छन्दः ललिता परमेश्वरदेव तसेमद्भागवगूढेति बीजं मध्यगूढेति शक्तिः शक्तिगूढेति गिरजं ललिता महात्रिपुरसुन्दरी प्रसादा सिद्धिध्वाना चिन्तिता परामत्तत्तेजपैर्योगः मूलमन्त्रेण करशरं धन्यासं कृत्वा ततः ध्यानं सिन्दूरारोपितमस्तकं। माणिक्यमौलिस्फुरत्तारायकशेखरः द्वितमुखे वातेरवक्षोरुहापाणिभ्यामलिपूर्णरक्तचषकं रक्तोत्तरं बिभ्रतीं सौभ्यां रक्तरक्तचर्मां नागेत्परावान्विताम् अरुणां करुणातरङ्गिताक्षीं कृतपाशाङ्कुशपुष्पबाणचापामणिदारिविरावतारजोपेहरमित्येतां विभावके भवानीं भावेत्तत्पासहस्तां निगजितवदनापद्भवत्राणपाक्षीं हेमाभापी सहस्रं करकलितरसद्देव भद्रं वराङ्गीं सर्वालङ्कारुक्तां बिरुदमवैतं भक्तनं भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरतां सर्वसम्पत्पदात्रीं सकुङ्कुमविलेपनामलिकचुम्बिककस्तूरिकां समन्तकृतेक्षणाम् अशरशापपाशा अङ्कुशाम् अशेषजनमोहिनिमरुडमालाभूषां जपाकुसुमवासुरं जपमिदो स्मरेदाम्बिकाम्। श्रीमाता श्रीमहाराज्ञ श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूतदेवतारसमुद्धत उद्यत्तानुसहस्रावसतर्भानुसमन्वितरागस्वरूपमाशाढ्य गौदानाराङ्कुशोज्ज्वलमनोरूपेक्षकोदन्ध्या पञ्चतन्मात्रसायक विचारणप्रमापूरामञ्चब्रह्माण्डमण्डलचम्पकाशोकबन्धानसौगन्धीकलसत्त्वच गुरुबिन्दमणिश्रेणीकरकोटीरमण्डिताष्टमी चन्द्रविभ्राज ललितस्तरशोभितामुखचन्द्रकनकामावदनाविशेषक वदनस्वरमाङ्गल्याग्रहतोरणचल्लिका वक्त्रलक्ष्मी परिवाहाचलङ्गीनावलोचन नवचम्पकपुष्पाभानासारङ्गविराजिता नाराकान्ते तिरस्कारेणासाभरणवासुरकदम्बमञ्जले कृत्वा कर्णपूरमनोहर आटङ्कयपरीभूतातमनोरमण्डल पद्मरागशनादस्य परिधारिकपोलभूः नवविद्रोबिम्बश्रीनिखारे निधनञ्जदा शुद्धविद्या पुराकाराभिज पङ्क्तिकर्पूरवीथिका मोदा समाकर्षिगन्धः इदसन्धापमाधुर्यविनिवत्सितगच्छविमन्दस्मितप्रभापूरामज्जत्कामेशमानसाम् अनाभरतसादृशाजुपदश्रीवराजिता कामेशबन्धमाङ्गल्यसूत्रशोभितगन्धः कनकाङ्गदकेयूरा कमनीयमुदामिदारत्नग्रैवे चिन्ताकरोरामुक्तापरन्विता कामेश्वरः प्रेमरत्नामणिप्रतिपदस्थितिः काम्भानभारतोभानितापनक्षद्भिः लक्षरोपाणता तावता समुन्नेयमध्यमसनभारवरं मध्यापट्टमन्तपरप्रिया अरुणारुणकौसुम्भावस्त्रभासत्कलितधे रत्नकिङ्किणिकारन्धारशनादामभूषिता कामेशनाथसौभाग्यवाप्तवरुप्रयान्वितः माणिक्यमकुटाकाराचारद्वयविराजिता इन्द्रगोपापरिक्षिप्तस्वरतोळावलिङ्गिकागूढगुप्तागूढकृष्णादिविष्णप्रबलान्वितः नटदीदिसञ्चन्धानवज्जनतमो गुणः रतद्वयप्रवाचानापरागतसरोरुह शिञ्जानमणिमञ्जीरामण्डितश्रीपदाम्बुजामरादिवन्दगमन महारावण्यशेवदिः सर्वारुणमध्याङ्गे सर्वाभरणाभूषितां शिवा कामेश्वराकास्ता शिवा स्वाधीनवल्लभसुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायकचिन्तामणिग्रहन्तस्था पञ्चब्रह्मासनस्थिता महावत्माटवी संस्थाकदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घाता स्वयमानात्मैभवा अण्डासुरवदोद्धत्ता शक्तिसेना समन्विता सम्पत्करसमारूढा सिन्धुरमणसेविता अश्वारूढाधिष्ठिताश्वता कोटिकोटिविरावृता चक्रराजारथारूढा सर्वायुधरक्षिता ये चक्ररथारूढा गणेपरिसेविता चक्ररथारूढा गन्धामाता शक्तिविक्रमहर्षिता विद्यापराक्रमाणोपनिरीक्षणसमुत्सुका वण्डपुत्रवदोद्धत्तावाराविक्रमान्विता मन्त्रण्यं भागरसा विषङ्गवदोषुरः विशुद्धप्राणहरणावाराहे वीरनन्दितः कामेश्वरपदारोगाकल्पितश्रीगणेश्वर महागणेशनिर्विघ्नयन्त्रापहर्षिता वण्डा सुरेर्मुक्ता सप्तप्रत्यर्थपक्षिभिः कराङ्गुलिनगोत्पन्धानारायणशाक्तिभिः महापाशुपदासाङ्गे निर्गता सुरसैनिका कामेश्वरा सदग्धा सवण्डा सुरशौन्यकब्रह्मोपेन्द्रमहेन्द्राभि देवसंस्कृतवैभवाहरणेन्द्राभि संहर्तकामसञ्जीवनौषधिः श्रीमद्वाग्वकूटैका स्वरूपमुखपङ्कज अण्डादः कटिपर्यन्ता पञ्चकूटस्वरूपशक्तिकूटैकतापन्नकण्टकोभागकारधि पूरमन्त्रातिका मूलकूटत्रयकरेभर कुलामृतैकरसिका कुलसङ्केतपाणिः कुलाङ्गना कुलान्तस्थकौटणी कुलयोगितकुलासमयान्तस्थसमाजातरतत्परा मूलाधारकनिलय ब्रह्मग्रन्थिविवेदने मणिपूरान्तरिता विष्णुग्रन्थिविवेदने आज्ञाचक्रान्तरसारुद्धग्रन्थिविवेदने सहस्रारं भुजारुणसुधा साराविवर्षिणिः तटिलता समर्थिः शक्त्यक्षोपरिसंसितः महाशक्तिः कुण्डलिनी विसुतन्तोतर्यसि भवानी भावरागन्धा भवानन्दमुदारिका भद्रप्रिया भद्रमूर्ति भद्रसौभाग्यदाय सत्यप्रिया भक्तिगन्धा भक्तिवश्यावजापः शाम्भवी शारदाराध्या सर्वाणि सर्वदायिनी शातवी श्रीकरे सात्वी शरश्चन्द्रनिवारणा शातोदरी शान्तिमतिः निराधारनिरञ्जना निर्लेपा निर्मला नित्या निराकारिका पुरः निर्गुणा निष्कला शान्ता निर्कामनिर्वप्लव नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निरसृजा नित्यशुद्धा नित्यबुद्धः निरवध्या निरन्तरा निष्कारणा निष्कलङ्क निरुपाधि निरीश्वरा निराकरागवतने। निर्मदावदराजनिश्चिता निरहङ्कारः निर्मोहा मोहनाशिनी निर्ममावताहन्त विश्वापापापनाशिनी निष्क्रोधाक्रोधशमनी निर्मोवादोपनाशिनी निःसंशया संशयग्नि स्वभावनाशिनी निर्विकल्पा निराभात निर्भेदा भेदनाशिनी निर्नाशावृत्तवदति श्रीहा निष्परिग्रह निस्तुरारीरचिकरा दुर्पा नृत्यः दुर्लभा दुर्गमा दुर्गः दुर्गहन्ते सुखप्रभः दुष्टतोरा दुराधारशमनी दोषभरिता सर्वज्ञा सान्ध्यकरणसमानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सत्यमृतता सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्रलोकमनोन्मनी माहेश्वरी महादेवी महालक्ष्मी बलप्रिया महारूपा महापूजा महापातकनाशिनी महावाजा महासत्त्वा महाशक्ति महारथिः महाबोधा महेश्वर्या महावीर्या महाबला महाबुद्धि महासन्धि महायोगेश्वरेश्वरी महातन्त्र महामन्त्र महायन्त्र महासना महायागान्तमाराध्या महाभैरवपूजिता महेश्वर महाकल्पा महाताण्डवसाक्षिणी महाकामेशमेशी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचाराध्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटियोगिनीगणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यका चारुरूपा चारुभासः चारुचन्द्रकलाधरः चराचरजगन्नाथ चतुराजकेतुः पार्वती पद्मनयन पद्मनागा समप्रभा पञ्चवेदसमासिद्धा पञ्चब्रह्मस्वरूपे चिन्मये परमानन्दा विघ्नादोषविघ्नानाथात्मके यरूपा कर्मा धर्मा विश्वरूपा जागरणे स्वपन्ते ते सात्विका स्वप्ना प्राकात्मिका तुल्या सर्वा वस्त्वावस्तः सृष्टिकर्ते ब्रह्मरूपा गोप्ते गोविन्दरूपिणी संभाणस्वरूपा तिरोधानकरिशदाशुवानुग्रहदा पञ्चकृत्यपरायणः भानुमण्डलमध्यस्था भैरवी भगवाने पद्मासना भगवती पद्मनाभसहोदरी उन्मेषदृशोत्पन्नविपन्नवो रामविः सहस्रदेशवदना सहस्राक्षी सहस्रपादा ब्रह्मजगजननी वरुणस्वविवाहे विचक्रारूपनिगमा पुण्या पुण्या प्रकटागत श्रीमत्सिन्धूः सकलासन्दोह शक्तिसम्पुटमोक्षिता पुरुषार्थकृता पूर्णा भोगिनी भुवनेश्वरी अम्बिका राजगजरा हरिब्रह्मण सेविता नारायणीनाथरूपा नामरूपा निवृत्तः रीचारी देवदेवत्यायेयोपादेवस्ता राजा राजा राज्ञे रम्या राजीवलोचना रञ्जनी रमणीरसा रणकिङ्किणिलेखना रमा राकेन्द्ररूपार्थिप्रिया रक्षा वैराक्षिकर्मीरामानपरम्परा कामिकावकरारूपाकम्बकुसप्रिया कल्याणी जगतीगन्ध करुणारससागर कलावती करारापाकाराकाराम्बरी प्रिया वरदामाननैना मारुणेवतविघ्ना विश्वादिकवेदवेद्या विघ्नासुरनिकासने विधात्रीयजुकरणे विष्णुमाया विराजन क्षेत्रस्वरूपक्षेत्रे क्षेत्र क्षेत्रप्रपारणे क्षेवृत्तिविनिर्मुक्ता क्षेत्रपारा समर्थिता विजया विमला वन्द्या वन्द्यार्जुनवत्सरवान्भागजीवामकेशे वन्यमण्डलवासने भक्ति भक्तपुरस्सरः पशुपाशिमोन्नसंवृता शेषपाषण्डसदाचारा प्रवर्तिता आपप्रिया सत्तष्टा समाना समानासन्दकारुणेता वसराध्या धर्मध्यातमोपहासिभिः सर्वदरक्षातः श्रीकरसर्वणे स्वात्मानन्दा लवी गोता संहत्यानन्दसन्ततिः पराप्रत्यक्षते रूपा पश्यन्ते परदेवता मद्यपावैकरिरूपा भक्तमानसंसिता कामेश्वरः प्राणाणि गतज्ञातामपूजितः शृङ्गारसम्पूर्णाजियाजानन्दरसितः ओड्याणपीडनीया बिन्दुमण्डलवासने ततो यागाक्रमानाट्यहस्तर्पणवर्तिता सत्यप्रासादिक विश्वसाख्यं साख्यवर्तिता शरण्यवेदान्ता षाड्गुण्यपरिपूरिता नित्यगृह्णाजगभवाजगभाणसुरागे नित्यषोडशिकारूपा श्रीकण्ठाद्दशरीरिणे प्रभावति प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्ता स्वरूपिणी निर्विदाहारा विद्या विद्या स्वरूपिणी महाकामेशरेखा कुमुधागादकौमुदी भक्तहार्तमो वेदा भानुमद्भावसन्ततिः शिवदूती शिवाराध्या शिवमूर्ति शिवन्तरे शिवप्रिया शिवपरा शिष्टेशा शिष्टपूर्तः अप्रमेया स्वप्रकाशा मनोवाचा मगोचरा चित्तस्ते चेतनारूपा जडशक्ति जडमृगः गायत्रीयावती सन्ध्यः द्विजबृन्दशैलितः तत्पातरा तत्त्वमयी पञ्चकोशान्तरस्थितः निःसीवै भारत्ययवरावदशामि नरकोटरक्ताशिवरपादकण्ठभूः चन्दनाकरविद्धानि चाप्रे कुशोप्रिया कुशलाकोपनाकारा गुरुबन्धा पुरेश्वरी पुरबन्धार्या कौरवाक्यतत्परसेवितः कुमारगणनाथां पुष्टे मतिधृतिः शान्ते सत्यवते कान्ते नन्दिने विद्यराजने तेजोवती त्रिनयना गौराक्षी कामरूपिणी मालिनी हंसिनी मातः अनया सरवासन सुमुखी धरणे सुभ्रूः शोभना सुरनायका कालकण्ठी कान्तिमती क्षोभिणी सुस्वरूपिणी वज्रेश्वरी वामदेवी वयो वस्त्रायुर्ग्रहा सिद्धेश्वरी सिद्धविद्याः सिद्धमातेशस्वनिः विशुद्धे चक्रुण्या रक्तवर्णा विलोचना खट्वाङ्गादिप्राणा उदनैकसमन्विता पायसान्नप्रिया सक्तवशलोकभयङ्कर्यं मृतानि वहा शक्ति संवृता नाट्येश्वरी अनाहता विनया श्यामा भावधरप्रिया दंष्टोज्ज्वलाक्षमाराधि धरा रुधिरसंसिताः काला रात्रशक्रोधा। सिद्ध्वदनप्रिय महावीरेन्द्रवरद लाकिन्यम्भास्वरूपिणी मणिपूराब्जनेवतनत्र संविदः वज्रादिकैतोपेतानामर्यादिभिरावतरक्तवर्णामां सनिष्ठागूढान्नप्रीतमानस तमस्तमस्तकलाकिन्याभासु साकिन्याभास्वरूपिणी स्वादिष्ठानामजगता चतुर्वक्त्रमनोहरा शूराध्या सम्पन्नपीतवर्णादिकर्मितः मे दोनिष्ठावतो प्रीतापन्यन्याति समन्विता लब्धानसत्त्वजा कान्ययोपदार्थे मूलाधारां प्रजारोण पञ्च वक्त्रात् संसङ्कुशाकरुणावरदाभिषेकः मद्भोदरा सकृत्ता साकिन्याभासरूपिणी आज्ञाचक्रापीडशुक्लवर्णाशरानना लज्जा संस्थां सर्वदे मुख्यशक्ति समन्विता हरिदानैकरसिका आकिन्दुपदान्धे सहस्रदलपद्मस्था सर्ववर्णोपशोभितः सर्वायुधतरः शुक्ला संहिता सर्वतोमुखिः सर्वोदरः प्रियदत्ताया किन्याभासरूपिणी स्वाहा स्वधा मतिर्मेधा उदिस्मृतिरुणतमः पुण्यकीर्ते पुण्यलभ्या पुण्यश्रवणकीर्तनः पुलोमजाप्सा बन्धमोसने बन्धुरानकः विमर्शरूपिणि विद्याः वेदादिकप्रसोः सर्वव्याधिप्रशमने सर्वत्वनिवारणे अग्रगण्याशङ्करूपाकलिकल्मषराशनि कात्यायनी कालहन्त्रि भवनाक्षनिषेवितः ताम्बूलकोत्तमकेतानिमेकसोमपामृताक्षिमोहिनीमत्याभिणामिलत्रूपिणी नित्यतृप्ता भद्रवीरेन्द्रियनिकरेश्वरी ऐत्रातीवासनानव्य महाप्रलयसाक्षिणी पराशक्ति परानिष्ठा प्रज्ञारूपिणी मातृकाणां मातृकामरूपिणी महाकैलासनिहामृतामृतोलतः महनीयतया मूर्ति महासाम्प्रतिसरणे आत्मविद्या महाविद्या श्रीविद्या कामसेवितः श्रीषोडशाक्षरविद्या त्रिमूला कामकोटिकः कटाक्षकिङ्करीभूता कमलाकोटिसेवितः शिरस्थितः चन्द्रनिभामानस्येन्द्रदौर्भवः हृदयस्थाने प्रख्यातिकोणान्तरहितः द्राक्षाणि दैतहन्त्री तक्षयघ्नविनाशनिः धराम्भोर्गतिर्दाक्षेतरहासोत्तरमतिः गुरुमूर्तिर्गुणम्भिः को वाता को जन्मभूः देवेषु दण्डनीतिस्था दहराकाशरूपिणी तदेवन्मुखराकण्ठहरिमण्डलपूजित कलात्मिका कलानाथा काव्यानापि सचामरवाणी सविलक्षणसेवितः आदेशकरणेघाता परमापावनाकृतिः अनेककोटि ब्रह्माण्डनिर्मितविग्रहात् काली केवला पुरुषा कैवल्यप्रदानि त्रिपुरादिजगद्वन्द्यात्मोक्ति त्रिदशेश्वरी दक्षरेन्द्रगन्धाणसन्धूरतिलकान्तः उमाशेरेन्द्रनिका गौरी गन्धर्वसेवितः विश्वकर्मा स्वर्णगर्भा वरदामागरीश्वरी ध्यानगन्धा परिच्छेदा कालदा कालविग्रह सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी गोपामुद्रासलीलाकृतब्रह्माण्डमण्डल अदृश्यदृश्यविद्या विद्यार्थी योगिनी योगदा योग्या योगानन्दा युगन्धर इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा स्वप्रतिष्ठाः सदा सद्रूपदाधि अष्टमूर्तिजायत्रिलोकयात्राविनाधि एकाग्निभूमरूपा निर्द्वैताद्वैतवचितः अन्नदा वसुदा बुद्धा ब्रह्माद्वैतस्वरूपिणी बृहदेकामये ब्रह्मानन्द हरिप्रिया भाषा रूपा बृहस्सेना भावा भावात्मकः सुखाराध्याशुभकरे शोभना शोभनागतिः राजा राजेश्वरी राजराजी राजवल्लभा राजकृपा राजपीठनिवेशित यश्चाः राजलक्ष्मी कोशनाथा चतुरङ्गवरेश्वरी साम्राज्यसत्प्रसन्धा सागरवेकटा दीक्षिता दैत्यशमनी सर्वलोकावशङ्करी सर्वार्थसावित्री सच्चिदानन्दरूपिणी देशकाला परिचिह्ना सर्वदा सर्वमोहिनी सरस्वती शास्त्रमही गुहाम्बावृक्षरूपिणी सर्वोपाधि विनिर्मुक्ता सदाशिवदेवताः सम्प्रदायेश्वरी साध्ये गुरुमण्डलरूपिणी पुरोकीनावताराध्या मायामधुमतीमहि गणाभागोक्षकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रे रक्षामूर्तिरूपिणी सनकादि समाराध्या शिवध्यानप्रदानि चित्करानन्दकलिका प्रेमरूपा प्रियङ्करी नाम पारणप्रीतानन्द्यविद्यानरेश्वरी विद्याजगदधिष्ठानामुक्तिदामुक्तिरूपिणी दासक्रियालयकविध्यानम्भादिवन्दितः भवदावा सदा वृष्टिकापरण्यगवादर दौर्भाग्यदोलवातरजनाथान्तर्विक्रमः आद्यादिचन्द्रिका भक्तचित्तकैकिकरागरः रोगपर्वतदम्भोरमृत्तसारपटारकः महेश्वरी महाकाली महाग्रास महाशर अपर्णाचण्डिका चण्डः मुण्डासनशोधने क्षराक्षरात्मिका सर्वलोकेशी विश्वधारणे विवर्गता च सुभगा त्र्यम्बका च गुणात्मिकः स्वर्गापवर्गता शुद्धा जपा पुष्पद्रा गतिः भोजोवती तिथिधरा इन्द्ररूपा प्रियव्रता दुराराध्या दुरादर्शा पाठमेकसप्रिया महती मेरुले बन्धार्कुसप्रिया वीराराध्या विराटरूपा विरजा विश्वतोमुखिः प्रत्यग्रूपपराकाशा प्राणध प्राणरूपिणी मार्ताण्डभैरवाराध्या मन्त्रिणी नस्तराजदोः त्रिपुरेशे जयसेन्यः निस्त्रयगुण्या परापः सत्यज्ञानन्दरूपा सामरस्य परायण कपर्दिनी कला माला कामदुःकामरूपिणिः कलानिधिः कालकला सग्राशेवतिः पुष्टा पुरातना पूजा पुष्करा पुष्करक्षण परं ज्योतिः परं धाम परमाण परत्परः आशहस्ता। पाशहन्त्रे परमन्त्रिवेदने मूर्तामूर्तः नित्यतृप्ता मुनिवानसंसिका सत्यव्रता सत्तरूपा सर्वान्तर्यामि ब्रह्माणे ब्रह्मजनने बहुरूपा प्रचतः प्रसवित्रे प्रचण्डाग्नः प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चाशक्तिरूपिणी यत्प्रसूः मुकुन्दमुक्तमया मूलविग्रहरूपिणी भावध्यापरोहग्नि भवच्चक्रप्रवर्तिनि छन्दस्सारा शास्त्रसारा मन्त्रसारा तरोदरे दुधालकीर्तिरुद्धामा वैभववर्णकर्मिणि जन्मतत्त्वजरातत्त्वकरविश्रामानि सर्वोपनिषदुद्दशाशान्तापीठा परप्रियः वन्दे राघवाम्बस्तकविभागान्योनित कल्पनारहिता काष्ठा कान्ता कान्तात्मिकः कालकालमुक्ता कामकेचरमितः करः लीलाविग्रहनाथे अजाक्षय विनिर्मुक्ता मुक्ता क्षिप्रप्रसादिने अन्तर्मुखसमाराध्य बहिर्मुखसुदुर्लभा रगे त्रिवर्ण्यतिष्ठातिपरमारणे यदा मया स्वात्मा राम सदासतिः संसारपङ्कजमग्नः समुद्रतपङ्कः यज्ञक्रिया यज्ञकर्ते यजमानस्वरूपिणे धर्माधारा नराध्यक्षामरथा निवर्धने विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणि विश्वाघ्नासविश्वापविष्णवे विष्णुरूपिणे अजोनित्योनिर्या कूटस्थाकुलरूपिणे वीरगोष्ठिप्रिया वीर्यानैष्कर्धामारूपिणे विज्ञानकरणाकटविदग्धामैन्दवासन्तत्वादिका तत्त्वमयि तत्त्वमर्थस्वरूपिणे सामगानप्रिया सौम्यसदाशिवकुटुम्बिने सव्यामसमर्गसा सदुरापत्रिमं स्वस्ता स्वभावधरः धीरा धीरा समर्था चैतन्याद्या समाराध्या चैतन्यकुशोप्रिया सदोदिता सदा तुष्टा तरुणादित्यपारः दक्षिणा दक्षिणार्धः धनस्वैरकामजः गौरणी केवलादिका कैवल्यभद्राणि स्तोत्रप्रिया सत्यमते श्रुतिसंस्तवैभवा मनस्विनी मानवति महेशिमङ्गलार्तिः विश्वमाता जगन्नाथ कृष्णाक्षिवाणि सकलपापनमोधान परामोदा मनोमयीम् व्योमकेशी विमानस्सावध्रणि वामकेश्वरि पञ्चयज्ञप्रिया पञ्चप्रेत पञ्चाशनि पञ्चमे पञ्चभूतेशि पञ्चसञ्जोपचारणि शाश्वती शाश्वती शर्वदा शम्भुमोहि धराधरसमागम्यगर्भिणीरसमवर्धिनि दोषातीता गुणातीता सर्वातीता समर्पितः विनोदस्मकरे सुन्दरे सुरेशा शोभना यो निवृत्तादिकण्ठे शेतगुणां पचकोणः अनघात्याब्जः वाञ्छितासप्रदानि अभ्यासाभिषे ज्ञाता शरद्भाविकल्पके अभ्यासकरणामृतज्ञानप्रान्तदेवितः अपारगोपतां श्रीशिवाः शिवचक्रकामिका एवं श्रीविद्यादेव्याः नाम्ना साहस्रकञ्चकभूः शुक्लाम्बरधरं विष्णुं श्रीवरुणं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये सर्वमङ्गलमाङ्गल्यशिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हस्तबलवान् मङ्गलातनो हरितदेव रत्नं सुदिनं च देव नानाबलं चन्द्रबलं तदेव विद्यावनयजमानस्ते बलं देव लक्ष्मीपदे जयग्नोस्वरामिः आवस्तेषां जयस्तेषां बुधस्तेषां पराभवः येषामिन्द्रियव रक्षामृति यस्तो भजनान्तरः विनायकं गुरुं ब्रह्म विष्णुमेश्वरं सरस्वतीं प्रणम्यातो सर्वकार्यार्थसिद्धिः यत्र योगेश्वर कृष्णः यत्र पार्थोदनन्तरः तत्र श्रीविजयोबोधिः कृपानेशसदिर्नमः लक्ष्मीनारायणाभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः उमामहेश्वराभ्यां नमः इष्ट उमामहेश्वराभ्यः सचीपुरन्दराभ्यां नमः इष्टदेवताभ्यां नमः कुलदेवताभ्यां नमः ग्रामदेवताभ्यां नमः स्थानदेवताभ्यां नमः वास्तुपुरुषदेवताभ्यां नमः आदित्यादेवताभ्यां नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः निर्वाणस्य महागणपतिदेवता समेतः अष्टसिद्धिबुद्धिपरिवारपूर्वकः निर्विघ्नमस्तु। जातवेदसे सुरभामसोमपराधीयतनिर्भाविवेदः सरः परशाभिसुग्रान् विश्वानामिव सिन्धुं दुरितादग्निः नामद्विवर्णातपसा जलद्धिं वैरोचनिं कर्तवरे दृष्टाः दुर्गां देवीकं शरणमहं प्रपद्ये उदरसिदरसे नमः। अग्ने त्वं पारयानभ्यो अस्मान् वस्तः गणितदुर्गान् विश्वाः पुस्तप्रत्ये बहुनानवृद्धे भवालोकागणयागशं योगो विश्वानिनो दुर्गः जातवेदा सिन्धुं नराव दुरितादिपर्षयग्नेऽत्रिवन्मनसा ऋणानोऽस्माकं भवद्यपितातनूनाः ऋतनाशितकं सहमानवग्रमद्रिकं भुवेव परमतरस्साहात् सनः परशादिघ्राण विश्वाक्षामदेभ्यो दुर्गादग्निः रत्नोषैकमिच्छन्परेषु सनास्तकोतानभ्यजतस्यै। स्वाञ्चाग्नेतनवं प्रक्वय स्वासभ्यं च सौभगवाजस्वः गोविर्तिष्ठमयि सोनशिष्टं नवयन्तमिष्टोरणसञ्चरे परागस्य पृष्ठौ सम्पसानोः वैष्णविल्लोके हिमादित्तं कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। हिरण्यवर्णां हरिणीं सुवर्णसृजां सन्धां हिरण्मयीं लक्ष्मीं जातवेदो वहावह तां वावह जातवेदो लक्ष्मीः वनवगामिनीं यस्यां हिरण्यं विन्ध्येयं गामश्वं पुरुषामहम् अश्वपूर्वां प्रमध्यामस्तिनानप्रबोधिनीं निजं देवी भुवद्वहे सैवां देवीं दशदाहम् स्वपितां हिरण्यप्राकारमार्धां चलन्तीं वृत्तां तर्पयन्तीं पद्मे स्थितं पद्मवर्णं तां विभोपत्वेयस्यं चन्द्रां प्रभासां विशदां ज्वलन्तीं श्रियं लोके देवदुष्टः वदानहं तां पद्मनेहिं शरणमहं प्रपद्ये लक्ष्मीर्वेणश्यतां तावृणे आदित्यवर्णे तमसो जिनादो वनस्पतिस्तवरक्षोदबिल्वः तस्य पराजलसावन्तमायां तरायास्तमायाः लक्ष्मीः उपयतुमां देवसनकीर्तिश्रवणिनः सह नातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिददामिनकृत्यपासावनं ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् आभूतिमसंवृद्धिं च सर्वां निर्णमे गृहात् नन्दद्वारान्तरादर्शामित्तमिष्टाङ्कर्षणीः ईश्वरीकं सर्वभूतानां तां योपत्रेयस्यं मनसः काममाकोटिं वाचत्सत्तवशीभिः पशूनां रूपमन्यस्तभिः श्रीश्रेषितानुषः तद्वदेनाप्रजाभूतमयि सम्भवतद्गमस्यं वासयने परिमातरं पद्ममानिः आपसंसिद्धाचक्रे वसने गृहे विशुदेवीं मातरं श्रियं वासयने गृहे आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीजातवेदो महावः आर्द्रां पुष्करणीं पुष्टिं सुवर्णां भवानिं सूर्यां हिरण्मयीं लक्ष्मीजातवेदो महावः आर्द्रां महाजातवेदो लक्ष्मीः परमकामिनीः यस्यां हिरण्यं विन्ध्येयं प्रभुत्वं सा भूताश्वस्माविन्ध्येयं पुरुषाणहं यस्य किमहितो भूत्वः जपजाताचाकमन्त्रं अश्वदायितगोदायितनदाय महावदे धनं देहे दशदाहं देवी सर्वकामाशितैः पद्मारणे पद्मे पद्मपत्रे पद्मप्रिय पद्मदादाक्षे विश्वप्रियवष्टमनोनुकूले तत्त्वादपद्ममयि पुत्रः पौत्रः धनं धान्यमस्तश्वां विरेर्च दशानं भवसि माता वैष्वन्तं करोतु तां धनमग्ने धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिवर्णं धनमस्तु ते वैरतैः सोमं पिब पदपत्राः सोमं धनस्य सोमिनोः मच्छिन्ना सोमिनैः नत्रोदोर्धमासरिनरोपाशवामतिः भवन्ति गतपुण्यानाहं भक्तानां श्रीसोहोक्तजपे सह वर्षन्ते विपावरजवोऽग्रस्य रोहान् सुरविवेकान्वितः ब्रह्मद्विषोचः यासा पद्मासनस्ताविपरगर्जरे पद्मपत्रादाक्षी गम्भीरावत्तनाभिः सरफलतामुद्रवस्तोतेः लक्ष्मीदिविरजन्ते मणिगणगजते सामिताङ्गेरुकुम्भैः नित्यं सामत्वहस्ताः ममोऽसद्गृहे सर्वमाङ्गल्ययुक्ताः लक्ष्मीं क्षीरसमुद्ररातनयं श्रीरङ्गदामेश्वरीः दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरं श्रीमन्मन्थकटाक्षरब्धब्रह्मेन्द्रगन्धाधरं मां त्रैलोक्यकुटुम्बिनीं सरसरं वन्दे मुकुन्दप्रियां सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वतीः श्रीलक्ष्मीवरलक्ष्मी च प्रसन्ना भव सर्वतः पराङ्कुशोपाशौरीतिबुद्धां करैर्वहद्यं कुमलासनस्तां माराक्तकोटिप्रतिभां नेत्रां वदेनमाद्यां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्यशिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते सरसजनकये सरोजहस्ते धवलकराञ्चुकदण्डमालशोभे भगवते हरिवल्लभप्रसीदवाक्यामिष्टपत्नीं शुभां देवीं माधवीं माधवप्रिय विष्णो प्रियसखीं देवीं नमामि चिदवल्लभान् महादेवेशमित्रहरिष्णपत्नीं शिवे तन्नो लक्ष्मीं प्रचोदयात् श्रीवत्सवायुष्यमारोग्यमावीरत्वावानमयते धनं धान्यं पशुं भवतु दीर्घवायुः ऋणारोगर्गाग्रहवामाचित्तवः प्रजाशोकमनस्तापनश्चन्द्रम सर्वतः ॐ शान्तिः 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 प्रार्थनाय विद्महे कन्याकुमारी मे तन्नो दुर्गेः प्रचोदयात्। प्रातःकालसन्ध्या पूजां विधिमान् समस्तिवतापिर्मः निरदाराः अभिषेकस्नानं समर्पयामि। ॐ शान्तिः शान्तिः शान्तिः। ओमतः स्थानामन्तर्दङ्कणार्थे ओमतः गन्धं गहाणं देवेति पुत्रवं दिव्यचन्दनविलेपनं सुरावीशं त्यक्तं दर्शनादिव्यपराणगन्धां धारयामि। गन्धं गहाणं देवेति पुत्रवं दिव्यचन्दनविलेपनं सुरावीशं त्यक्तं दर्शनादिव्यपराणगन्धां धारयामि। समस्तदेवताभ्यः अलङ्करणार्थे कुङ्कुमं तामलं दिव्यं कामिनीकासङ्कुमः कुङ्कुमयार्चिते देवी सौभाग्यं देहि देवी कुङ्कुमचूर्णां समर्पयामि। ॐ वनस्पतिरसोत्पन्नो गन्धाढ्यो गन्धवत्तमः आघ्रेय सर्वदेवानां। ಓಂ ಶ್ರೀ ಸ್ವಾಮಿಯೇ ಸುತನೇ ಚಿತ್ತನೇ ಓಂ ಶ್ರೀ ಸ್ವಾಮಿಯೇ ಓಂ ಶ್ರೀ ಸ್ವಾಮಿಯೇ ಓಂ ಶ್ರೀ ಸ್ವಾಮಿಯೇ. ಶರಣಮಯ್ಯಪ್ಪ. ಓಂ ಶ್ರೀ ಚಿತ್ತನಯ್ಯಪ್ಪ ಸ್ವಾಮಿಯೇ ಶರಣಮಯ್ಯಪ್ಪ. ಶ್ರೀ ಸ್ವಾಮಿ ಶರಣಮಯ್ಯಪ್ಪ.